श्रीमद्भागवत अथाष्टपंचाशतमोध्याय श्रीशुक उच एक पांडवान्द्र प्रतीता पुरषोत्तम इंद्रस्थम दृष्ट्वा दृष्ट पार्थ मुकुंदमखिश्वर उत्तस्थुर्युगपवीर प्राणामुख्यमिवागतम् परिष्वज्याच्युतं वीरा अङ्गसङ्गहतैन सह सानुरागस्मितं वक्त्रं वीक्ष्य तस्य मुदं ययुः युधिष्ठिरस्य भीमस्य कृत्वा पादाभिवन्दनं फाल्गुनं परिरभ्याथ यमाभ्यां चाभिवन्दितः परमासन आसीनं कृष्णाकृष्णमनिन्दिता नवोढाव्रीडिता किञ्चिच्छनैरीत्याभ्यवन्दत तथैव सात्यकिः पार्थैः पूजितश्च अभिवन्दितः निश्यसादासनेन्ये च पूजिताः परुपासत प्रथौ समागत्य कृताभिवादनस्तयाति हारदारद्रृषाभिरंबितः अप्रुष्टवांसतां कुशलं सहस्नुषाम पितृश्वसारं परिपृष्ठबन्धवः तमाह प्रेम वैक्लव्य प्रेमवैक्लव्यरुद्धकण्ठाश्रुलोचना स्मरन्ती तान् बहून् क्लेशान् क्लेशापायात्मदर्शनं तदैव कुशलं नोऽभूत् सनाथास्ते कृता ज्ञातिन् ज्ञातीन्नः स्मरता कृष्ण भ्राता मे प्रेषितस्त्वया न तेऽस्ति स्वपरभ्रान्तिर्विश्वस्य सुहृदात्मनः तथापि स्मरतां शश्वत् क्लेशान् हंसीहृदि स्थितः युधिष्ठिर उवाच किन्न आचरितं श्रेयो न वेदाहमधीश्वर योगेश्वराणां दुर्दर्शो यन्नो दृष्टः कुमेधसाम् इति वै वार्षिकान् मासान् राज्ञा सोऽभ्यर्थितः सुखं जनयन्नयनानन्दमिन्द्रप्रस्थौकसां विभुः एकदार्थमारुह्य विजयो वानरध्वजम् गांडीवम धनुरादाय यो तूनाऊ चाक्षयसा साकम कृष्णेन सन्नद्धो विहर तुम विपिनम वनम बहुव्यालम्रगाकिरनम प्राविषत परवीरह तत्रा अविद्यत्सरेर्व्याग्रान सूकरान महिषान दूरुन शरभान गवयान खडगान हरिनान छशशल लकान तानिन्युकिंकरा राग्न्य मिद्यान परवन्युपागते तृट पर बिभत्सूय मुनामात तत्रोपस्पृश्य विशद पीवा वारी महारथौ कृष्ण ददृश तो कन्या चरती चारुदर्शन ताद्यवरारोहाँ सुद्विजा रुचिरानना पेशिस् सख्या फालगुन प्रमदोत्म काम क्या सिश्रोणी कूत किंचिकिकीर्षसी मने तां पति कथयशोभ कालिंद्युवाच अहम देव सवितुर्दुता पति विष्णु वरेण्यम वरद तपरमस्थिता न्यं पति वृणे वीर तमृते श्रीनिककेतन तुष्यताे स भगवान्कुंदो नाथ संश्रय काीति सख्याता वसा यमुना जले निर्मिते भवने पित्रा यावदच्युतदर्शनं तथावदद्गुडाकेशो वासुदेवाय सोपितां रथमारोप्य तद्विद्वान् धर्मराजमुपागमत् यदैव कृष्णस्सन्दिष्टः पार्थानां परमाद्भुतं कारयामास नगरं विचित्रं विश्वकर्मणा भगवांस्तत्र निवसन् स्वानां प्रियचिकीर्षया अग्न ये खांडवम दा तो अर्जुन सारथि सोग्निस्तुष्टो धनुरदा ध्यान श्वेता रथ नृप अर्जुनाया क्षय तूण वर्म चाभेदमस्त्रि मयच्च मोचि वन सभा सख्य उपहरत युर्योधन सैसी जलस्थल आययौ द्वारकां भूयः सात्यकिप्रमुखैर्वृतः अथोपयेमेकालिन्दीं सुपुण्यस्तृक्ष ऊर्जिते वितन्वन् परमानन्दं स्वानां परममङ्गलं विन्दानुविन्दावावन्त्यौ दुर्योधनवशानुगौ स्वयंवरे स्वभगिनीं कृष्णे सक्तां न्यषेधतां राजाधिदेव्यास्तनयां मित्रविन्दां पितृश्वसुः प्रसह्य हृतवान् कृष्णो राजन् राज्ञां प्रपश्यताम् नग्नजिन्नाम कौसल्य आसीद राजाति धार्मिकः तस्य सत्या भवत् कन्या देवी नाग्नजिति नृप नतां शेकुर नृपावोढो मजित्वा सप्त गोवृषान् तीक्ष्ण श्रृंगान् सुदुर्धर्षान् वीरगंधा सहान् खलान् तां श्रुत्वा वृषजिल्लभ्यां भगवान् सात्वतां पतिः जगामकौसल्यपुरं सैन्येन महतावृतः सकोसलपतिः प्रीतः प्रत्युत्थानासनादिभिः अर्हणेनापि गुरुणा पूजयन् प्रतिनन्दितः वरं विलोक्याभिमतं समागतं नरेन्द्रकन्या चकमे रमापतिं भूयादयं मे पतिराशिशोमलः करोतु सत्या यदि मे धृतो व्रतैः बिभर्ति श्री रब्जजह सगिरिश सहलोकपालय लीला तनु स्वकृत सेतु परिप्सयेशह काले ददत स भगवान ममकेन तुष्येत अर्चितम पुनरित्याह नारायण जगतपते आत्मआनन्देन पूर्णस्य करवाणी किमलपकह श्री शुक उवाच तमाह भगवान कृतासन परिग्रहह

गुणकदा नो यस्ंगे शीर्वस्यन पाईनी किं तस्म कृत पूर्व समय सातर्षभ पुसा वीरपरीक्षा कन्यावरपरीसया सप्तते गोवृषा वीर दुर्दुरव एकतर्भग्ना सुबहवो भिन्न गात्र नृपात्मज यदि मे निगृहीता शिवस्तु वैएवा यदु वरो भवान अभिमतो दुहितुरमे श्रीयपते एवम समयमाकर्ण्य बध्वा परिकरम प्रभुहु आत्मनम सप्तधा कृत्वा नग्रुण्हा लीलयैवतान बध्वा तान् दामभि शौरीर भग्न हतौ जसह व्यकर्श लिलया बालो दारुमयान यथा ततः प्रीतस्सुतां राजा ददौ कृष्णाय विस्मितः तां भगवान् विधिवत् सदृशीं प्रभुः राजपत्न्यश्च दुहितुः कृष्णं लब्ध्वा प्रियं पतिं लेभिरे परमानन्दं जातश्च परमोत्सवः शङ्खभैर्यानकाने दुर्गीतवाद्यद्विजाशिषः नरा नार्यः प्रमुदिताः सुवास्रगलङ्कृतः दशधेनुसहस्राणि पारिबर्हमदाद् विभुः युवतीनां त्रिसाहस्रं निष्कग्रीवसुवाससां नवनागसहस्राणि नागाक्षतगुणान् रथान् रथा नरान् दम्पतीरथमारोप्य महत्यासेन यावृतौ स्नेहप्रक्लिन्नहृदयो यापयामासकोसलः श्रुत्वैतदरुरुधुर्भूपानयन्तं पथिकन्यकां भग्नवीर्याः सुदुर्मर्षा यदुभिर्गो वृषैः पुरा तानस्य तशरव्रा तान् बन्धुप्रिय कृदर्जुनः गाण्डीवि कालयामास सिंहः क्षुद्रमृगानिव पारिबर्हमुपागृह्य द्वारकामेत्य सत्यया रेमे यदूनामृषभो भगवान् देवकीसुतः श्रुतकीर्तिः सुतां भद्रामुपयेमे पितृष्वसुः कैकेयीं भ्रातृभिर्दत्तां कृष्णः सन्तर्दनादिभिः सुताञ्चमद्राधिपतिर्लक्ष्मणां लक्षणैर्युतां स्वयंवरे जहारैकः ससुपर्णः सुधामिव अन्याश्चैवं विधा भार्याः कृष्णस्यासन् सहस्रशः भौमं हत्वा तन्निरोधा दाहृताश्चारुदर्शनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्दे उत्तरार्धे अष्टमहिष्युद्वाहो नामाष्टपञ्चाशत्तमोऽध्यायः श्रीकृष्णार्पणमस्तु